આર્ય ચાણક્ય શીતકાલા અસ્તિ જનેષુ કમલાન વિતરતુ મહારાજ ઇદાનીન અહમ કમલાન મમ ગૃહે નયામિ પ્રભાતે વિતરિષ્યામિ તથા કરો તો ભવાન. त्रयचोराः प्रविशन्ति. चंद्रगुप्तस्य मंत्री चाणक्य एतत् तस्य गृहम् अत्र तेलदीप समीपे पीठं पुस्तकानि धनं कुत्र अत्र तु नास्ति द्वितीयं प्रकटं प्रवसामः. आश्चर्यं तेत्यम् अधिकमस्ति कमला समीपे एवं सन्ति तथापि एषः स्वयं कम्बलस्य उपयोग न करोति अथवा शयनं करोति तर्हि चाणक्य पृच्छामः ज्ञातव्यम् एतत् तस्य रहस्यम् एतत् अस्तं साहसम्. आर्य वयं चोराः स्मः चोराकार्ये आगताः महोदय आश्चर्यमस्ति शैत्यमस्ति कम्बलस्य समीपं सन्ति तथापि भवान् किमर्थम् उपयोग न करोति. यते कमलान मम कृते न दरिद्रजना कृते सन्ति यत वस्तु अस्माकं नास्ति तस्य उपयोगं पापम्. अरे रे वयं प्रतिदिनं पापं कुर्मः चोराकार्ये बुद्धपूर्तिं कुर्मः वयम् अद्य पापं न करिष्यामि. जयतु.